ग्रहणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हर्तुमिरविः। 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 ग्रहणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हर्तुमिरविः।
ग्रहणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हर्तुमिरविः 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 ग्रहणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हर्तुमिरविः
ग्रहणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हर्तुमिरविः ग्रहणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हर्तुमिरविः ग्रहणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हर्तुमिरविः ग्रहणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हर्तुमिरविः ग्रहणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हर्तुमिरविः ग्रहणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हर्तुमिरविः ग्रहणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हर्तुमिरविः ग्रहणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हर्तुमिरविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तुमिविदुः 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 रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तुमिविदुः
रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः।
रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडां हर्तु मे कुजः।
भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगताम्बैकृत्सदावृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः।
भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। भूमिपुत्रो महातेजा जगतां वैकृसदृष्टिकृदृष्टिहर्ता च पीडं हर्तु मे कुजः। उत्पातो रूपो जगतां चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडं हर्तु मे बुधः। उत्पातो रूपो जगतां चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडं हर्तु मे बुधः। उत्पातो रूपो जगतां चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडं हर्तु मे बुधः।
उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः।
उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः।
उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वां पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः।
देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः।
देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः निक्कशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हरतु मे भृगुः।
दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तु मे भृगुः
दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रपुस्तारग्रहणां च पीडां हर्तुमे भृगुः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तुमे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिव
शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो
विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः सूर्यपित्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हर्तु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे शिखि महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे शिखि महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे शिखि महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे शिखि महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे शिखि महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे शिखि महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे शिखि महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे शिखि महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे शिखि महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे शिखि महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे शिखि महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे शिखि महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे शिखि
महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशस्य पीडां हर्तु मे शिखि।
महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुशोर्ध्वकेशश्च पीडां हर्तु मे शिखि। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हर्तु मे तमः। अनेक रूप वर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हर्तु मे तमः। अनेक रूप वर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हर्तु मे तमः। अनेक रूप वर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हर्तु मे तमः। अनेक रूप वर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हर्तु मे तमः।
अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः।
अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः।
अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः।